श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं एकाक्षर्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 5 अध्यायम् 5 देवासुर युद्धम्। ओं नमः चण्डिकायै। व्यासोवाच इति श्रुत्वा सहस्राक्षः पुनराह बृहस्पतिं युद्धोद्योगं करिष्यामि हयारेर्नाशनाय वै। नोद्यमेन विना राज्यं न सुखं न च वै यशः। निर्द्यमं न संशन्ति कातरा न च योऽसोद्यमाः। यतीनां भूषणां ज्ञानं सन्तोषो हि द्विजन्मनाम्। उद्यमशत्रुहननं भूषणं भूतिमिच्छताम्। उद्यमेन हतस्त्वाष्ट्रो नमुचिर्बलयेव च तथैनं निहनिष्यामि महिषं मुनिसत्तम। बलं देवगुरुस्त्वं मे वज्रमायुधमुत्तमं सहायस्तु हरिर्नूनं ततो मापतिरव्ययः। रक्षोघ्नान् पटमे साधु करोम्यद्य समुद्यमं स्वसैन्याभिनिवेशं च महिषं प्रतिमानद। व्यासोवाच इत्युक्तो देवराजेन वचस्पतिरुवाचः सुरेन्द्रं युद्धसंरक्तं स्मितपूर्वं वचत् तदा। बृहस्पतिरुवाच प्रेयामि न चाहं त्वां न च निर्वारयाम्यहं। संदिग्धेऽत्र जये कामं युध्यत्तच्च पराजये न तेऽत्र दूषणं किञ्चित् भवितव्येष चीपते। सुखं वा यदि वा दुःखं विहितं च भविष्यति न मया परिज्ञातं भावि दुःखं सुखं तथा यद्भार्याहरणे प्राप्तं पुरा वासववेत्सिः। शशिना मे हृता भार्या मित्रेणा मित्रकर्षण स्वाश्रमस्तेन सम्प्राप्तं दुःखं सर्वसुखापहं बुद्धिमान् सर्वलोकेषु विदितोऽहं सुराधिप क्व मे गता तदा बुद्धिः। यथा भार्या हृता बला तस्मादुपाय कर्तव्यो बुद्धिमद्भिः सदा नरैः। कार्यसिद्धि सदा नूनं दैवादीनासुराधिप। व्यासोवाच तच्छ्रुत्वा वचनं सत्यं गुरो सार्धं सचीपतिः। ब्रह्माणं शरणं गत्वा नत्वा वचनमब्रवीत्। पितामहसुराध्यक्ष दैत्यो महिषसंज्ञकः गृहीतु कामस्वर्गं मे बलोद्योगं करोत्यलम्। तेनाहं भीतोऽस्मि त्वत्सकाशमिहा गतः। सर्वज्ञोऽसि महाप्राज्ञ साहाय्यं कर्तुमर्हसि। ब्रह्मोवाच गच्छामः सर्व एवाद्य कैलासं त्वरिता वयं शङ्करं पुरतः कृत्वा विष्णुं च बलिनां वरं ततो युद्धं प्रकर्तव्यं सर्वैः सुरगणैः सह। मिलित्वा मन्त्रमादाय देशं कालं विचिन्त्य च फलाफलमविज्ञाय विवेकमपहाय च साहसं तु प्रकुर्वाणो नरपतनमृच्छति। व्यासोवाच तन्निशम्य सहस्राक्षः कैलासं निर्जगामः। ब्रह्माणं पुरतः कृत्वा लोकपालसमन्वितः स्तुत्वा तं देवदेवेशं कार्यं प्रोवाच चात्मनः। महिषात् तद्भयं चोग्रं वरदानमदोद्ददात्। तदा कर्ण्यभयं तस्य विष्णुर्देवानुवाचः करिष्यामो वयं युद्धं हनिष्यामस्तु दुर्जयं। व्यासोवाच इति ते निश्चयं कृत्वा ब्रह्म विष्णुहरीश्वराः स्वानि स्वानि समारुह्य वाहनानि ययुःसुराः। ब्रह्महंस समारूढो विष्णुर्गरुडवाहनः शङ्करो वृषभारूढो वृत्रः गजसंस्थितः। मयूरवाहनस्कन्दो यमो महिषवाहनः कृत्वा सैन्यसमायोगं यावत् ते निर्ययुःसुराः तावत् दैत्यबलं प्राप्तं तृप्तं।
बाणैः खड्गैस्तथा प्रासैः मुसलैश्च परश्वदैः कदापि पट्टिशैशीलैः शक्रैश्च शक्तितोमरैः मुद्गरैर्पिन्दीपालैश्च हलैश्चैवातिदारुणैः अन्यैश्च विविधैरस्त्रैः निर्जग्नुस्ते परस्परं सेनानिश्चिष्टुरस्तस्य गजारूढो महाबलः मघवन्तं पञ्चभिस्तैः सायकैः समताडयत् धुराशाटपितं तां चित्वा बाणे बाणां स्वरान्वितः हृदये चार्धचन्द्रेण ताडयामास तं कृति बाणाहतस्तु सेनानी प्राप मूर्छां गजोपरि करिणं वज्रगादेन स जगानकरे ततः तद्वज्रा गच्छ वीर महाबाहो जहीन्द्रं मदगर्वितं वरुणादीन् परान् देवान् हत्वा गच्छ ममान्तिकं व्यासोवाच तच्छ्रुत्वा वचनं तस्य पिटालाख्यो महाबलः आरुह्य वारणं मत्तं जगाम त्रिदशाधिपं वासवस्थं समायान्तं दृष्ट्वा क्रोधसमन्वितः जगान विशिखैस्तीक्ष्णैः राशिविषसमप्रभैः स तु चित्वा शरां स्तूर्णं स्वशरैः चापनिसृतैः पञ्चाशद्भिर्जगानाशु वासवञ्च शिलीमुखैः तदेन्द्रोऽपि च तान् बाणां छित्त्वा कोपसमन्वितः जगानविशिखैस्तीक्ष्णैः राशिविषसमप्रभैः स तु छित्त्वा शरां स्तूर्णं स्वशरैः चापनि स्वकरे निहतो नागः चकारार्थस्वरं मुहुः परिवृत्य जगानाशु दैत्यसैन्यं भयातुरं दानवस्तु गजं वीक्ष्य परावृत्य गतं रणात् समाविश्य रथे रम्ये जगामाशु सुरान् रणे दुराशाटपितं वीक्ष्य रथस्थं पुनरागतम् अहनद्विशिखैस्तीक्ष्णैः राशिविषसमप्रभैः सोऽपि कृतचकारोग्रां बाणवृष्टिं महाबलः बभूव तुमुलं युद्धं तयोस्तत्र जयैषिणोः इन्द्रस्तु बलिनं दृष्ट्वा कोपेन कुलितेन्द्रियः जयन्तमग्रतः कृत्वा युयुधे तेन संयुतः जयन्तस्तु श्रितैर्बाणैः तं जगानस्थानान्त स बाणाभिहतस्तावन्निपपातरथोपरि अतिवाह्य रथं सूतो निर्जगामरणाजिरात् तस्मिन् विनिर्गते दैते पिटालकेतमूर्छिते जयशब्दो महानासीत् दुन्दुभीनां च निःस्वनः सुरा प्रमुदिता सर्वे तुष्टुपुस्तं शचीपतिं जगुर्गन्धर्वपतयो ननु तुष्टाप्सरो गणाः सुकोपमहिषः श्रुत्वा जयशब्दं सुरैः कृतं प्रेषयामास तत्रैव ताम्रं परमदा ताम्रस्तु बहुभिशार्दं समागम्य रणाजिरे शरवृष्टिं चकाराशु दाटित्वा निवसागरे वरुणपाशमुद्यम्य जगाम त्वरितस्तदा यमश्च महिषारूढो तत्र युद्धमभूद्घोरं देवदानवयोर्मितः बाणैः खड्गैश्च मुसलैः शक्तिभिश्च परश्वतैः दण्डेन निहतस्ताम्रो यमहस्तोद्यतेन च न चचालमहाबाहुः सङ्ग्रामाङ्गणतस्तथा चापमाकृष्य वेगेन मुक्त्वा तीव्राञ्जलिमुखान् इन्द्रादीनहनत्तूर्णं ताम्रस्तस्मिन् रणाजिरे तेऽपि देवाशरैर्दिव्यैः निशितैश्च शिलाशितैः निजग्नुर्दानवान् क्रुद्धां तिष्ठतिष्ठेति सुकृशुः निहतस्तैः सुरैर्दैत्यो मूर्छामापरणाङ्गणे हाहाकारो महानासीत् दैत्यसैन्ये भयातुरे इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे दैत्यसैन्ये पराजयो नाम पञ्चमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।